श्रीलक्ष्मी रमणं नवमी गौरी रमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। वैयाकरणभूषणसारः। अस्य ग्रन्थस्य कर्ता सः कौण्डभट्टः। मङ्गलश्लोकः तेन क्रियते। श्रीलक्ष्मीरमणं नौमि अहं कौण्डभट्टः श्रीलक्ष्मीरमणं नौमि। लक्ष्म्याः रमणः लक्ष्मीरमणः, श्रीयुतः लक्ष्मीरमणः, तया सहितः लक्ष्मीरमणः श्रीलक्ष्मीरमणः तं श्रीलक्ष्मीरमणम्। अहं कौण्डभट्टः श्रीलक्ष्मीरमणं श्रीमन्नारायणं महाविष्णुं नौमि वन्दे। स च लक्ष्मीरमणः कथं विद्यते इत्युक्ते गौरीरमणरूपिणं सः गौरीरमणरूपी विद्यते। गौर्याः रमणः गौरीरमणः शिवः। गौरीरमणस्य रूपं गौरीरमणरूपम् इत्युक्ते शिवस्य किञ्चित् रूपं विद्यते, काचन आकृतिः विद्यते। सा आकृतिः तत् रूपं कथम् उच्यते? गौरीरमणरूपम् इति उच्यते। गौरीरमणरूपम् अस्य अस्ति इति गौरीरमणरूपी इत्युक्ते विष्णु शिवस्य यत् शरीरं विद्यते, शिवस्य या आकृतिः विद्यते, यत् रूपं विद्यते, तत् तदेव रूपं कस्य विद्यते? श्रीमन्नारायणस्य विद्यते। इत्युक्ते शिवस्य शरीरम् इति अस्माभिः यत् शरीरं निर्दिश्यते, तस्य शरीरस्य अन्तर्यामी विद्यते नारायणः। एवञ्च परमशिवस्य रूपं कस्य विद्यते? महाविष्णोः विद्यते। तर्हि परमशिवस्य यत् रूपं तत् रूपं कस्य विद्यते? यदि महाविष्णोः विद्यते तर्हि कथं वा तद् रूपं परमशिवस्य रूपम् इति उच्यते? शिवस्य रूपम् इति नैव वक्तुं शक्यते किल। ये किञ्चित् रूपं शिवरूपत्वेन परमशिवरूपत्वेन अस्माभिः यद्रूपम् आश्रीयते, यद्रूपं स्वीक्रियते, तद्रूपं वस्तुतः शिवः इति कश्चन विद्यते किल। तस्य न रूपम्, अपि तु विष्णोः एव तद्रूपम् इत्युक्ते सर्वत्र अन्तर्यामितया महाविष्णुः विद्यते इति तात्पर्यम्। परन्तु गौरीरमणरूपिणम् इत्युक्तत्वात् गौरीरमणः इति कश्चन, तस्यापि शिवः, तस्यापि शिवस्य अन्तर्यामी विद्यते लक्ष्मीरमणः इत्युक्ते अन्तर्यामी लक्ष्मीरमणः। तदनन्तरं कः विद्यते? शिवः विद्यते। शिवस्य किञ्चित् शरीरं विद्यते। शरीरं शरीरी कः? शिवः। तस्य शरीरिणः अन्तर्यामी कः? तर्हि परम्परया तादृशशरीरवान् कः? लक्ष्मीरमणः भवति। प्रथमं सः शिवः गौरीरमणः तद्रूपवान् भवति, तदनन्तरं तद्वारा अयमपि तद्रूपवान् भवति। तर्हि तात्पर्यं किम् इत्युक्ते सर्वत्र अन्तर्यामी विद्यते, सर्वमपि रूपं तस्यैव रूपं, वस्तुतः इतरस्य रूपमिति अस्माभिः आमन्यते। भवतु श्रीलक्ष्मीरमणं नौमि। तर्हि गौरीरमणरूपिणं श्रीलक्ष्मीरमणं नौमि। यतः इत्युक्ते यस्मात् श्रीलक्ष्मीरमणात्, यस्य श्रीलक्ष्मीरमणस्य सकाशात् एतत् सर्वं जगत् एतत् इदमः तु सन्निकृष्टं समीपतरवर्ति तैतदो रूपं। समीपतरवर्ति यत् जगत् विद्यते, परिदृश्यमानम् इदं जगत् विद्यते, सर्वं जगत्, न तावत् एकं जगत्, अपि तु सर्वम् एतत् जगत्
एतत् सर्वं जगत् कीदृशम् एतत् जगत् विद्यते स्फोटरूपं स्फोटः इत्युक्ते शब्दः रूपम् इत्युक्ते अर्थः स्फोटरूपम् इत्युक्ते स्फुट्यते अर्थः अनेन इति स्फोटः इत्युक्ते स्फुटविकसने बुध्यते इत्यर्थः यस्मात् अर्थबोधः भवति सः स्फोटः इत्युक्ते शब्दः रूप्यते इति रूपम् इत्युक्ते अर्थः रूप्यते निरूप्यते शब्देन किं निरूप्यते तर्हि रूप्यते इति रूपम् इत्युक्ते रूपं नाम अर्थः स्फोटः शब्दः रूपम् अर्थः स्फोटश्च रूपं च स्फोटरूपे स्फोटरूपे अस्मिन् सः इति स्फोटरूपम् अस्मिन् जगति किं विद्यते स्फोटः च विद्यते रूपं च विद्यते तर्हि स्फोटरूपात्मकं विद्यते इत्यर्थः इदं जगत् कथं विद्यते स्फोटरूपात्मकम् अर्थात् स्फोटात्मकं रूपात्मकं च विद्यते अर्थात् शब्दात्मकम् अर्थात्मकं च विद्यते अर्थात् प्रपञ्चः द्विविधः शब्दप्रपञ्चः अर्थप्रपञ्चः जगति द्विविधं शब्दजगत् अर्थजगत् एतदुभयं विहाय अन्यत् किमपि नास्ति अयमेव लोकः कुत्रचित् शब्दः कुत्रचित् अर्थः तद्वाच्यः एतदुभयात्मकमेव वागर्थाविव सम्पृक्तौ इति उक्तं किल वाक् विद्यते स्फोटः अर्थः विद्यते रूपम् वागर्थप्रतिपत्तये जगदस्थितरो वन्दे इति अतः स्फोटरूपात्मकम् एतत् सर्वं जगत् यतः यस्य श्रीलक्ष्मीरमणस्य सकाशात् विवर्तते उत्पद्यते इति सामान्यतया अर्थः परन्तु तस्मात् श्रीलक्ष्मीरमणात् शब्दरूपम् अर्थरूपं च इदं जगत् वस्तुतः न उत्पद्यते अपितु उत्पद्यते इव उत्पद्यते विवर्तते इत्युक्ते विवर्तवादः विवर्तते इत्युक्ते विद्यमानमिव भाति वस्तुतः न तर्हि यथा वा मृगमरीचिकायां जलम् उत्पन्नमिव उत्पद्यते उत्पद्यते इव उत्पद्यते उत्पद्यते उत्पन्नमिव भाति यथा वा रज्ज्वां भुजङ्गमः उत्पन्नः इव भाति तद्वत् श्रीलक्ष्मीरमणे रज्ज्वां भुजङ्गमः मृगमरीचिकायां जलं श्रीलक्ष्मीरमणे जगत् जगत् विवर्तते रज्ज्वां भुजङ्गमः विवर्तते विद्यमानः इव भाति मृगमरीचिकायां जलं विवर्तते विद्यमानमिव भाति जलम् लक्ष्मीरमणे स्फोटरूपं जगद् विवर्तते इत्युक्ते शब्दात्मकः अर्थात्मकश्च प्रपञ्चः विद्यमानः इव भाति तर्हि तत्र भुजङ्गमः नास्ति रज्जुः एव विद्यते रज्जुः एव सत्यभूता भुजङ्गमः असत्यः जलं नास्ति मरीचिकायां तर्हि मरीचिका एव सत्यभूता जलं तावत् श्रीलक्ष्मीरमणे जगति विद्यमानमिव इत्युक्ते जगत् असत्यं लक्ष्मीरमणः एव वास्तविकः परन्तु भुजङ्गमः रज्ज्वामेव विद्यमानः इव भाति भुजङ्गमः मरीचिकायां विद्यमानः इव न भाति जलमपि मरीचिकायामेव विद्यमानः इव भाति न तु रज्ज्वां तद्वत् जगत् कुत्र एव विद्यमानमिव भाति श्रीलक्ष्मीरमणे एव न तु गौरीरमणे
अतः तादृशं श्रीलक्ष्मीरमणं नौमि। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद् विवर्तते। अशेषफलदातारं भवाब्धितरणे तरिं शेषाशेषार्थलाभार्थं प्रार्थये शेषभूषणं। शेषभूषणं प्रार्थये। शेषभूषणः इति कश्चन। कथं विग्रहः? शेषस्य भूषणं विद्यते अयं। शेषस्य भूषणम्, अतः शेषभूषणः। शेषः कः? आदिशेषः। आदिशेषस्य भूषणं विद्यते कः? महाविष्णुः। तदुपरि एव शेते। अतः यदि महाविष्णुः तत्र न विद्यते तदानीं सः शेषः वस्तुतः शेषः एव, न तु विशेषः। परन्तु सः विशेषतया विशिष्टतया सः आचर्यते इत्युक्ते तर्हि तत्र कारणं किं? महाविष्णोः शयनमेव। शयानः महाविष्णुरेव। अतः शेषस्य भूषणं विद्यते, अतः शेषभूषणः। अथवा शेषः भूषणं विद्यते यस्य महाविष्णोः भूषणत्वेन, तस्यापि भूषणतया एव विद्यते किल, सः शेषभूषणः। तादृशशेषभूषणं प्रार्थये। कीदृशः सः? अशेषफलदाता विद्यते सः शेषभूषणः। फलम् अशेषं च तत् फलं च अशेषफलम् अथवा अशेषानि तानि फलानि अशेषफलानि। अशेषफलानि अशेषफलानां दाता अशेषफलदाता, तम् अशेषफलदाता। शेषः इत्युक्ते अवशिष्टः, अशेषः इत्युक्ते यः कोऽपि नावशिष्टः, अर्थात् सर्वः। सर्वं फलं, सर्वमपि फलं दातुं प्रभवति। सर्वफलदाता अशेषफलदाता, तं शेषभूषणं प्रार्थये। पुनः कीदृशः अयं? तरिः विद्यते। तरि द्रविडभाषायां कट् तरि इति उच्यते। तरि संस्कृतभाषायामपि तरि इत्येव। तीर्यते अनेन इति तरिः। जलतरणं यत् करणत्वेन आश्रित्य जनाः जलं तरन्ति, तस्य करणस्य किं नाम? तर्हि। तीर्यते। तरिं तरणसा तीर्यते अनया इति तर्हि। तीर्यते, नदी तीर्यते अथवा जलं तीर्यते अनया, अनेन साधनेन। अतः तस्य साधनस्य किं नाम? अथवा तरन्ति अनया, जनाः तरन्ति। जनाः तरन्ति। किं तरन्ति, कं तरन्ति इति तत्र न उच्यते। जनाः तरन्ति। तत्रापि तरणसाधनं किम्? इदमेव। तरन्ति अनया इति तर्हि। नौकादिकम् उच्यते। अयं शेषभूषणः कथं विद्यते? तरिः विद्यते। वस्तुतः तरिः किम्? अयं न तर्यान इति न तर्यान तथा कश्चन किञ्चित् क्षेत्रं विद्यते। तथा शिवः कस्मिंश्चित् क्षेत्रे तथा उच्यते। अनन्तरं वदामि। तर्हि अत्र शेषभूषणः महाविष्णुः एव तर्हि इति उच्यते। तर्हि रूपकमेव। वस्तुतः तर्हि नास्ति, परन्तु तर्हि इव तर्हि। तर्हि कुत्र विद्यते? जलप्रदेशे विद्यते। तस्याः तरेः सदृशः विद्यते। गौः इव गौः। जाट्यमान्द्यादिगुणविशिष्टः लक्षणया गौः इति उच्यते किल, तद्वत् तत्र तरेः यः गुणः, यः धर्मः,
तत् सदृशः धर्मः अस्मिन् विद्यते इति कारणात् अयमपि शेषः शेषभूषणः तर्हि परन्तु सा तावत् तर्हि वास्तविक अभितरणे साधनं विद्यते अयं तावत् शेषभूषणः कस्य अभ्येः तरणे साधनः विद्यते इत्युक्ते भवाब्धिः भवः संसारः इत्युक्ते पत्नी न अपि तु जगत् भवरूपस्य अभ्येः वास्तविकजलाब्धेः तरणे साधनं विद्यते तर्हि भवाब्धेः तरणे साधनं विद्यते शेषभूषणः अतः तरणसाधनं सर्वमपि किमिति उच्यते तर्हि इति उच्यते यथा वा तस्य साधनस्य तर्हि इति नाम तथा अस्यापि शेषभूषणस्य तर्हि इति व्यपदेशः एवं च भवाब्धितरणे तर्हि अशेषफलदाता तादृशं शेषभूषणं प्रार्थये किं प्रार्थये किं वा अहं प्रार्थये किमर्थं प्रार्थये शेष अशेष अर्थलाभार्थम् अर्थलाभः प्राप्तिः अर्थप्राप्त्यर्थं प्रार्थये अर्थः इत्युक्ते किं धनं भवतु अर्थस्य लाभः इत्युक्ते किञ्चित् अथवा ईषत् अर्थस्य लाभः अलं वा इत्युक्ते न अशेषस्यापि अशेषः इत्युक्ते सर्वः सम्पूर्णः सम्पूर्णस्यापि अर्थस्य लाभाय इत्युक्ते सर्वस्यापि धनस्य लाभाय प्रार्थयामि किम् इत्युक्ते न शेषस्य शेषः कः आदिशेषः तस्य तत्सम्बन्धिनः अशेष अर्थस्य लाभार्थम् आदिशेषसम्बन्धी अर्थः कः इत्युक्ते आदिशेषः एव पतञ्जलिरूपेण अवततार तस्य एव कृतिः महाभाष्यं महाभाष्यस्य यः अर्थः तस्य अर्थस्य सम्पूर्णतया प्राप्तिः नाम ज्ञानाय अवबोधाय अहं शेषभूषणं एवं च अत्र अर्थः न धनरूपः अपि तु वाच्यार्थरूपः अतः शेषस्य यः एव अशेषार्थाः शेषस्य पतञ्जलिमहर्षेः एव अशेष अर्थाः तेषाम् अर्थानां लाभार्थं शेषभूषणं प्राप्यते अत्र औचित्यमपि विद्यते किमर्थमहं शेषभूषणं प्रार्थये इत्युक्ते यतः अयं पतञ्जलिः शेषस्य अवतारः स च शेषः यतः महाविष्णोः भूषणं विद्यते भूषणम् इत्युक्ते महाविष्णुः अधीनः एव किल सः तर्हि यदि अहं महाविष्णुं प्रार्थयामि तर्हि सः महाविष्णुः स्वस्य परिकरं शेषं सः कदाचित् आज्ञापयेत् हे शेष त्वया पतञ्जलिरूपेण यः ग्रन्थः प्राप्तः तस्य ग्रन्थस्य ये अर्थाः सन्ति तेषाम् अर्थानां बोधाय अस्मै अनुगृहाण इति वक्तुं सः प्रभवति अत एव अहं शेषभूषणं विष्णुमेव प्रार्थये न तु शिवं प्रार्थये शेष अशेष अर्थलाभार्थं कः प्रार्थनीयः शेषभूषणः एव प्रार्थनीयः न तु अशेषभूषणः शिवः कथं विद्यते अशेषभूषणः विद्यते अशेषमपि तस्य भूषणं विद्यते किल अतः सः अशेषभूषणः न तु शेषभूषणः सोऽपि शेषभूषणः एव शिवः शेषः इत्युक्ते सर्पः इति यदि स्वीकुर्मः तदानीं बहुभिः सर्पैः सः भूषितः परन्तु सः शेषः अयं शेषः न तत्र आदिशेषः इति कश्चन सः महाविष्णोः एव भूषणं वर्तते
तत्र शेषशब्देन सामान्यतया सर्पाः इति स्वीक्रियते तदानीमेव सः शेषभूषणः। एवञ्च यद्यपि उभावपि शेषभूषणौ तथापि अत्र शेषभूषणः महाविष्णुः। तदेव पूर्वं सूचितं श्रीलक्ष्मीरमणम् अशेषफलदातारं भवाब्धितरणेतरिं शेषाशेषार्थलाभार्थं प्रार्थये शेषभूषणम्। अतः पाणिन्यादिमुनीन् प्रणम्य पितरं रङ्गोजिभट्टाभिधं द्वैतध्वान्तनिवारणैकफलिकां कुम्भाववाग्देवतां रुण्ढिं गौतमजैमिनीयवचनव्याख्यातृभिर्भूषितान् सिद्धान्तान् उपपत्तिभिः प्रकटये तेषां वचः दूषये। क्रियापदद्वयं प्रकटये इति किञ्चित् क्रियापदं दूषये। अहं प्रकटये, अहं प्रकटये, अहम् इतः परम् एतत् सर्वं प्रकटये। किं प्रकटये इत्युक्ते गौतमजैमिनीयवचनव्याख्यातृभिर्भूषितान् सिद्धान्तान् उपपत्तिभिः प्रकटये। प्रकटीकरोमि। कान् प्रकटीकरोमि? सिद्धान्तान् प्रकटीकरोमि। कीदृशसिद्धान्तान् प्रकटीकरोमि? गौतमजैमिनीयवचनव्याख्यातृभिर्भूषितान् सिद्धान्तान् प्रकटये। इत्युक्ते अस्माकं वैयाकरणसिद्धान्ताः सन्ति। सर्वेपि वैयाकरणाः स्वस्वसिद्धान्तान् सम्यक् जानन्ति, परन्तु स्वस्य सिद्धान्ताः यथा वा इतरशास्त्रकारैः दूषिताः इति सर्वेपि न जानन्ति स्म तदानीम्। எனக்கு என்னுடைய சித்தாந்தத்தை ஆத்வா என்னை எப்படி திட்டான்னு எனக்கு தெரியாது. अतः अहम् इदानीं किं करोमि? गौतमजैमिनीयवचनव्याख्यातारः गौतमः किं गौतमप्रणीतं गौतम न्यायशास्त्रं विद्यते। गौतमप्रणीतसूत्राणि सन्ति। तद्वत् जैमिनीयवचनानि सन्ति। जैमिनेः इमानि जैमिनीयानि तद्वत् जैमिनीयानि वचनानि। जैमिनीयं वचनं नाम जैमिनीयं सूत्रं, जैमिनिप्रणीतं मीमांसासूत्रं। गौतमवचनम् इत्युक्ते गौतममहर्षिप्रणीतं न्यायसूत्रं। तर्हि मीमांसासूत्राणि न्यायसूत्राणि। महर्षिणा गौतमेन वैयाकरणसिद्धान्ताः न दूषिताः, महर्षिणा जैमिनिना वैयाकरणसिद्धान्ताः न दूषिताः। अपि तु तयोः महर्षिणोः यानि वचनानि सन्ति तेषां वचनानां ये व्याख्यातारः सन्ति, ये व्याख्यातारः सन्ति, तैः व्याख्यातृभिः अस्माकं सिद्धान्ताः दूषिताः। कथं वा दूषिताः? तैः उपपत्तिभिः, काभिः उपपत्तिभिः ते सिद्धान्ताः दूषिताः इति अहम् इदानीं प्रकटये। जैमिनीय गौतम जैमिनीय वचन व्याख्यातृभिः। अत्र कश्चन क्लेशः विद्यते। तत्र गौतमशब्देन गौतममहर्षिः न ग्राह्यः, अपि तु गौतममहर्षि प्रणीत गौतमेन कृतं गौतमम् इति, अथवा गौतमेन कृतानि गौतमानि इति तानि सूत्राणि ग्राह्यानि। तदानीमेव जैमिनीय इति पदेन सह तस्य अन्वयः भवति। जैमिनिना कृतानि जैमिनीयानि, गौतमेन कृतानि गौतमानि, गौतमानि च जैमिनीयानि च
गौतमजैमिनीयानि गौतमजैमिनीयानि च तानि वचनानि च इति तदानीमेव तेन सह अन्वयः तानि वचनानि च गौतमजैमिनीयवचनानि गौतमजैमिनीयवचनानां व्याख्यातारः गौतमजैमिनीयवचनव्याख्यातारः इति भवति इति केवलं अथवा एवं वक्तुं शक्नुमः एतदपेक्षया अन्यत् गौतमश्च जैमिनिश्च गौतमश्च जैमिनिश्च गौतमजैमिनी तदनन्तरं गौतमजैमिन्योः इमानि गौतमजैमिनीयानि आदिवृद्धिः गौ इत्यत्र औकारः विद्यते आदिवृद्धिः भवति एव क्लेशः न भवति गौतमजैमिनीयानि गौतमजैमिनीयानि च तानि वचनानि च इति तथा वक्तुम् अतः गौतमजैमिनीयवत् एवं च ताभ्यां महर्षिभ्यां दूषणं न कृतम् अपि तु व्याख्यातृभिः एव दूषिताः अस्मत्सिद्धान्ताः गौतमजैमिनीयवचनव्याख्यातृभिर्दूषितान् सिद्धान्तान् उपपत्तिभिः प्रकटये दूषितान् सिद्धान्तान् कथं वा ते दूषिताः इति प्रकटये तर्हि इतरशास्त्रकारैः वयं कथं वा दूषिताः इति प्रकटयसि किम् इत्युक्ते न तावता अस्य ग्रन्थस्य न परिसमाप्तिः अपि तु तेषां वचः दूषये तैः यथा तेषां दूषणानि सन्ति किल तानि दूषणानि अहं दूषये तैः याः उपपत्तयः प्रकटिताः ताः उपपत्तीः अहं दूषये गौतमजैमिनीयवचनव्याख्यातृभिर्दूषितान् सिद्धान्तान् उपपत्तिभिः प्रकटये इति एतावत्पर्यन्तं किञ्चित् वाक्यं तदनन्तरं तेषां वचः दूषये तेषां गौतमजैमिनीयवचनव्याख्यातॄणां वचः दूषये भवतु किं कृत्वा प्रकटये इति जिज्ञासायां प्रणम्य प्रकटये पूर्वकालिकक्रिया प्रणामः प्रणाम अनन्तरं प्रकटये तर्हि प्रणामविषयाः के कं प्रणम्य इत्युक्ते पाणिन्यादिमुनीन् प्रणम्य पाणिन्यादिमुनीन् प्रणम्य तर्हि प्रणामविषयाः पाणिन्यादयः त्रयः मुनयः एव किम् इत्युक्ते न तदपेक्षया पितरमपि प्रणम्य पिता इत्युक्ते तस्यैव पितृशब्दं यः प्रयुङ्क्ते तस्यैव सः पिता सर्वेषां किल तर्हि कौण्डभट्टस्य पिता मम पितरं प्रणम्य पितुः नाम किं रङ्गोजिभट्टाभिधः तर्हि रङ्गोजिभट्टः इति कश्चन तस्य रङ्गोजिभट्टस्य एव पुत्रः कः कौण्डभट्टः रङ्गोजिभट्टाभिधं पितरं प्रणम्य स च पिता कीदृशः इत्युक्ते पुंभाववाग्देवता सः वाग्देवता सदृशः इति हेतोः स एव रङ्गोजिभट्टाभिधः कथम् उच्यते वाग्देवता इति उच्यते वाग्देवता तथैव स्त्रीलिङ्गशब्दः एव प्रयोक्तव्यः यतः देवताशब्दः स्त्रीलिङ्गः अतः तथा एव प्रयोक्तव्यः मम पिता वाग्देवता वाग्देवता इत्युक्ते कथं वा स्त्रीरूपः वा तव पिता स्त्रीरूपः किम् इति प्रश्नः न पुंरूपः अपि तु वाग्देवता पुंभाव वाग्देवता वाग्देवता परन्तु पुंसः यः भावः सः भावः अस्ति इति सः पुंभावः पुंभावापन्नः वाग्देवता एव पुंरूपं धृत्वा आगतवती पुंभाववाग्देवता पुंभाववाग्देवता कः
रङ्गोजिभट्टाभिधः किमर्थं वाग्देवता इत्युक्ते वाग्देवता सादृश्यं विद्यते यदि स्यात् तदानीमेव वाग्देवता इति वक्तुं शक्यते। गो सादृश्यं यदि स्यात् तदानीमेव गौः इति वक्तुं शक्यते। अस्मिन् रङ्गोजिभट्टाभिधे पितरि किं वाग्देवता सादृश्यं विद्यते इत्युक्ते सत्यं द्वैतध्वान्तनिवारणैकफलिका। द्वैतम् इति किञ्चित् मतं, मध्वस्य मतं, माध्वानां मतं मध्वप्रवर्तितं। तच्च द्वैतं कथं विद्यते? ध्वान्तं विद्यते, तमोरूपं विद्यते। तादृशतमोरूपस्य द्वैतस्य द्वैतम् इति यत् ध्वान्तं तस्य निवारणमेव फलं विद्यते अस्याः वाग्देवतायाः। अस्याः वाग्देवतायाः फलं फलम् इत्युक्ते वाग्देवतायाः यः व्यापारः तस्य व्यापारस्य फलं किम् इत्युक्ते द्वैतरूपस्य ध्वान्तस्य निवारणमेव। द्वैतध्वान्तनिवारणैकफलिका का भवितुमर्हति इत्युक्ते वाग्देवता एव भवितुमर्हति। इतरजनेन द्वैतध्वान्तनिवारणं नैव कर्तुं शक्यते। केन वा द्वैतध्वान्तनिवारणं कर्तुं शक्यते इत्युक्ते वाग्देवतया एव। परन्तु रङ्गोजिभट्टाभिधेन पित्रा द्वैतध्वान्तनिवारणं कृतमित्युक्ते तर्हि सः किं रूपः? वाग्देवतारूपः एव स्यात्। एवञ्च वाग्देवता सादृश्यं विद्यते इति कारणात् रङ्गोजिभट्टाभिधः वाग्देवता द्वैतध्वान्तनिवारणैकफलिकां पुंभाव वाग्देवताम्। एवञ्च पाणिन्यादिमुनीन् प्रणम्य पितरं प्रणम्य ढुण्ढिविनायकः इति काश्यां कश्चन प्रसिद्धः तं च विनायकं प्रणम्य तदनन्तरं प्रकटये। पाणिन्यादिमुनीन् निवारणादिफलिकाम् इति कश्चन पाठः, निवारणैकफलिकाम् इति कश्चन पाठः। निवारणमेव फलम् इति। द्वैतध्वान्तनिवारणादिफलिकां पुंभाव वाग्देवतां रङ्गोजिभट्टाभिधं पितरं च प्रणम्य डुण्डिं च प्रणम्य तत्करोमि। तर्हि एते अद्वैतं नत्वा गणेशपादाब्जं गुरुनथ सरस्वतीं श्रीकौण्डभट्टः कुर्वेऽहं वैयाकरणभूषणम्। भूषणमिति कश्चन ग्रन्थः। भूषणग्रन्थस्य अयं मङ्गलश्लोकः। तदनन्तरं भूषणग्रन्थस्य वैयाकरणभूषणस्य सारः इत्युक्ते यथा मुक्तावलिः कारिकावलिः इति उच्यते। वस्तुतः एकः एव ग्रन्थः इति केवलं तत्र विद्यमानान् पद्यान् यदि स्वीकुर्मः तदानीं तस्य ग्रन्थस्य कारिकावलिः। तत्र व्याख्यानमिति स्वीकुर्मः तर्हि मुक्तावली इति नाम। व्याख्यानस्य एवं कारिकाविशिष्टस्य व्याख्यानस्य, अतः कारिकां विहाय केवलं व्याख्यानं न चलति। सर्वस्यापि पद्यस्य सर्वस्याः अपि कारिकायाः किञ्चित् काचन अवतारिका विद्यते किल। अवतारिकामेव स्वीकरोमि, कारिकां न स्वीकरोमि इत्युक्ते ग्रन्थः असम्पूर्णः एव स्यात्। परन्तु अवतारिकां विना पद्यं पठितुं वयं प्रभवामः। अवतारिकां विना पद्यं, तर्हि कारिकावली इति पृथक् ग्रन्थः, पद्यानि पृथक् ग्रन्थरूपाणि। तदनन्तरं पद्यस्य पद्यविशिष्टा व्याख्या विद्यते किल। पद्यविशिष्टा व्याख्या अथवा व्याख्याविशिष्ट पद्यानि, तेषां किं नाम मुक्तावली। तद्वदेव अत्र केवलपद्यस्य किं नाम भूषणम् इति नाम। व्याख्यानविशिष्टस्य भूषणसारः इति। श्रीकौण्डभट्टः अहं कुर्वे
अहम कुरुते अहम करोमि किं करोमि वैयाकरणभूषणं करोमि वैयाकरणभूषणस्य कर्ता श्रीकौण्डभट्टः तदेव परन्तु इतः पूर्वं भूषणसारः इति उक्तं किल इत्युक्ते भूषणसारस्यापि कर्ता भट्टः किं कृत्वा गणेशपादाब्जं गणेशः गणेशस्य पादाब्जं पादाब्जम् इति एकवचनं प्रयुक्तं विद्यते अतः गणेशस्य पादौ कथं स्तः इत्युक्ते अब्जसदृशौ स्तः अतः गणेशस्य पादावेव अब्जम् इति वक्तव्यम् पादावेव अब्जं पादाब्जम् उभयोः अपि एकाब्जसदृशत्वात् उभयोः मिलित्वा एकाब्जसादृश्यं विद्यते यदि एकं पादं पश्यामि तदानीम् एक अब्जसादृश्यं नास्ति उभावपि पादौ मिलित्वा यदि पश्यामि तदानीं यथा वा अब्जं वृत्तं विद्यते तथा वृत्तं विद्यते अतः एकाब्जसादृश्यं द्वयोः पादयोः विद्यते इति कारणात् द्वयोः पादयोः विषये एकवचन अब्जशब्दः प्रयुक्तः इति गणेशस्य पादाब्जं नत्वा पुनः अथ इत्युक्ते चकारार्थे गुरून् अथ सरस्वतीं तत्पूर्वं किमुक्तं तदेव अत्रापि उक्तं तत्र अधिकतया पाणिन्यादिमुनयः उक्ताः अत्र गणेशपादाब्जम् इत्युक्तं पूर्वश्लोके डुण्डिः इति उक्तं गुरूणि इति उक्तं तत्र पितरम् इति उक्तं पिता एव अस्ति गुरुः इति सरस्वतीम् इत्युक्तं सरस्वतीरूपः पिता एव इत्यपि निर्दिष्टः परन्तु अत्रापि नमनविषयाः त्रयः तत्रापि नमनविषयाः त्रयः तत्र सरस्वती पित्रोः ऐक्यम् अत्र सरस्वती पित्रोः पार्थक्यं तत्र अधिकतया मुनयः स्वीकृताः अत्र मुनयः पृथक् न निर्दिष्टाः गुरून् इत्यत्र गुरुषु एव तेषाम् अन्तर्भावः इति भेदः नत्वा गणेशपादाब्जं गुरूनथ सरस्वतीं श्रीकौण्डभट्टः कुरुवेहं वैयाकरणभूषणम् एतावता ग्रन्थस्य अवतारिका तदनन्तरं प्रथमकारिकायाः अवतारिकना मुन्नुरै अवतारिका भाषणम् उपोद्घातभाषणं पुरोवाक् प्राग्वाक् पुरोवचनं प्रारीक्षितप्रतिबन्धक उपशमनाय कृतं श्रीफणिस्मरणरूपं मङ्गलं शिष्यशिक्षार्थं निबध्नन् चिकीर्षितं प्रतिजानीते इदानीम् इतः परं फणिभाषितभाष्याब्धेः शब्दकौस्तुभः उद्भूतः तत्र निर्णीतः एव अर्थः संक्षेपेण इह कथ्यते इति काचन कारिका किञ्चित् पद्यम् एतस्मात् पद्यात् आरभ्य संख्याः क्रियन्ते अस्य पद्यस्य का संख्या प्रथमसंख्या दत्ता एतेषां पद्यानां मिलित्वा किञ्चित् नाम विद्यते वैयाकरणसिद्धान्तकारिकाः इति नाम वैयाकरणसिद्धान्तकारिकाणाम् अयमेव प्रथमश्लोकः इदमेव प्रथमं पद्यम् यदि प्रथमं पद्यं तर्हि मङ्गलश्लोकः करणीयः किल अत्र मङ्गलं किमपि न कृतं किल फणिभाषितभाष्यार्थेः इत्युक्ते तत्र मङ्गलं न कृतं किल इति प्रश्नः तदानीं न अत्रापि मङ्गलं विद्यते किं मङ्गलम् इत्युक्ते पतञ्जलिमहर्षि स्मरणरूपं मङ्गलं कथम् आरम्भवेलायामेव किं वदति फणिभाषितभाष्याब्धिः इति
भाष्यं कथं विद्यते अब्धि सदृशं विद्यते अतः भाष्याब्धिः भाष्यमेव अब्धिः भाष्याब्धिः तच्च भाष्यं केन भाषितं फणिभाषितं फणी इति कश्चन पतञ्जलि एवञ्च फणि स्मरणं पतञ्जलिस्मरणमेव मङ्गलम् एवञ्च कारिकाकारः किं चिन्तयति ग्रन्थस्य आदौ पतञ्जलिमहर्षिस्मरणमेव मङ्गलम् इति चिन्तयति अतएव अतः मङ्गलं कृतवानेव तदनन्तरं प्रश्नः भवतु मङ्गलकरणं विद्यते किल मङ्गलकरणं ग्रन्थस्य न अङ्गं ग्रन्थः इत्युक्ते तत्र ये विषयाः ते एव प्रतिपादनीयाः परीक्षा इत्युक्ते आरम्भे गणपतये नमः शिवाय नमः इति यदि कश्चन लिखति तर्हि न लेखनीयम् इत्येव वदति किं कारणं शिवाय नमः इति मङ्गलमेव परन्तु परीक्षा अङ्गं नास्ति वैयाकरणसिद्धान्त्यां तत्सर्वम् आगच्छति वा सिद्धान्तकौमुद्याम् अतः अतएव किं वदन्ति सर्वेपि परीक्षकाः एतत् सर्वं न लेखनीयम् इति वदन्ति तद्वत् फणिस्मरणं मङ्गलं भवतु नाम स्वीकरोमि तत् मङ्गलं ग्रन्थात् बहिः अस्तु इत्युक्ते तत्र लेखनी स्वीकरणात् अनन्तरं केवलं तत्र कपोलताडनं भवतु अथवा 10 वारम् अथवा 100 वारं नमस्कारं करोतु किमर्थं तस्य नाम उल्लेखः अत्र किमर्थं लेखनीयः इति प्रश्नः तदर्थं समाधत्ते न यदि ग्रन्थात् बहिः एव अर्थात् ग्रन्थस्य अन्तः मङ्गलं न कृतं ग्रन्थात् बहिः एव यदि मङ्गलं ग्रन्थकारः कुरुते तदानीं यः